Добрый день. Продолжаем наше занятие санскритом, чтение упражнений и текстов, написанных письмом Деванагари из учебника Кочергиной. Занятие 18, упражнение 6. Ким каришьяси, ква ясьяси, патин дракшяси кальяни кшипром, тван ратрау кутра гамишьяси, ахам тава грихам гамишьями, स सायं नैव गमिष्यति, यदा स गमिष्यति तदा त्वं किं करिष्यसि, यदा त्वं श्वः तत्र गमिष्यसि तदा अहम् अपि तत्र एव आगमिष्यामि, त्वं कदा लेखिष्यसि, अहं पत्रम् अधुनैव लिखामि, कृष्णः मालां करिष्यति इले कृष्णो मालां करिष्यति, रामो निरन्तरं वदिष्यति, त्वं सदा किं वदिष्यसि, कृष्णो वस्त्रं दास्यति, कृष्णो वस्त्रं नेष्यति, करिष्याम्येतदेव, भुवि कन्या तेजस्विनी सौम्य क्षिप्रमेव भविष्यति, यदा मुनिर्युष्मान् अभिभाष्यते तदा यूयम् अवधास्यध्वे, यदा नगरं यास्यथ तदा मम गृहं गमिष्यथ. Упражнение 7. Шлоки. Первая шлока. न कश्चिद् अपि जानाति किं कस्य श्वो भविष्यति, अतः श्वः करणीयानि कुर्याद् अद्यैव बुद्धिमान्. न कश्चिद् अपि जानाति किं कस्य श्वो भविष्यति, अतः श्वः करणीयानि कुर्यादद्यैव बुद्धिमान्. Здесь просто предложение. Харидварам гамишьями, татра ча гангая удгамам, हिमाचलं च द्रक्ष्यामि, सर्वासां देवतानां पूजां च विधाय स्वकीयं ग्रामं प्रतिनिवर्त्स्यामि. Занятие 19. Упражнение 4. रथेन जेता गच्छतु, नेत्रे स्वस्ति, श्रोतारो गुरोर्वचनैस्तुष्यन्तु, नेतारम् अनुसरामः, हे बाल पितरम् आपृच्छस्व, हे स्वसः पित्रोर्गृहे तिष्ठेः, ग्रामम् अद्य गच्छतम् इति मातरौ पुत्रावभाषेताम्, दुहितरो मातरं नमन्तु, दुहितरं पितरौ रक्षेताम्, स्वसारं भ्रातरो मातृः पुत्राश्च रक्षेयुः, भर्तारं भर्तुश्च पितरं मातरं च पत्नी देवान् इव पूजयेत्. जीवने कर्तार एव सुखम् अधिगच्छन्ति, शास्त्रस्य कर्त्रे पाणिनये नमः. अप्रदाता पिता वाच्यः, पुत्रश्च वाच्यो मातुररक्षिता. Пятое упражнение. Атха Шримад Бхагавад Гита
संजय उवाच पार्थ पश्यैतान् समवेतान् कुरून् इति। तत्रापश्यत् स्थितान् पार्थ पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि। Перецитация. तत्रापश्यत् स्थितान् पार्थ पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि. Занятие 20. Шри Винаяках. Часть 1. Аям каха. Аям Шри Винаяках. Ася пита каха. Ася пита Шри Парамешварах. Ася мата ка. Ася мата Шри Парвати. Ася भ्राता Шри Субрахмण्यः. पश्य विनायकस्य शरीरं नरस्येव आननं गजस्येव च वर्तेते अतोऽयं गजाननः इति नाम भजते. यद्यप्यस्य आननं गजस्येव वर्तते तथाप्यस्य दन्त एक एव. गजस्य तु द्वौ दन्तौ स्तः. गजस्येव अस्य मुखे शुण्डा विद्यते. Часть 2. विनायको विघ्नानां राजा अतो विद्यारम्भकाले बालास्तं नमन्ति तथा गम्यमानः स विघ्नान् अपोहति. गोविन्दः प्रतिदिनं विनायकं पूजयति. तेन स निर्विघ्नं सर्वाणि कार्याणि साधयति. त्वम् अपि प्रत्यहं विनायकं पूजय. तव अपि सर्वस्मिन् कर्मण्यविघ्नं भविष्यति. अतएव सर्वेपि वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा इति प्रार्थयन्ते. Занятие 21. Упражнение 4. Пура митхилаям джанако нама раджа бабхува. Тасья сута सीता नाम सारूपे शीले चानुपमा बभूव. सा चक्रे पादाभिवादनम् जगाम स्वपुरं नृपः. नारद उवाच राजोवाच सावित्र्युवाच संतानं परमो धर्म इत्याहुर्मां द्विजातयः. दुष्यन्तो राजा शकुन्तलां नाभिजज्ञे. Упражнение 5. पुरा किल दुष्यन्तो नाम राजा बभूव. स एकदा वनम् इयाय. तं तस्य सैनिका अमात्याश्चानुजग्मुः. तस्मिन् कानने दुष्यन्तो बहून् मृगान् जघान. मृगे च दिव्याश्रमपदं ददर्श. तस्य सैनिकाः
पूर्वस्मिन् एव स्थाने तस्थुः। कण्वस्ययं ऋषिराश्रम इति ज्ञात्वा तं प्रविवेश। प्रविश्य च को नु भो अत्रेति पप्रच्छ। अनुगृहीतोऽस्मि। Спасибо за внимание.